ओम नमो भगवते वासुदेवाय। अथ कदरीयस्य वैकुंठप्रापणम् आह्निककथनं च। नाम एकोनत्रिंशोऽध्यायः। पुण्यशीलसुशीलावूचतुः विभो प्रयाहि गोलोकं कथमत्र विलम्बसे। पुरुषोत्तमसान्निध्यं त्वया लब्धं विशेषतः। कदर्य उवाच बहूनि मम कर्माणि सन्ति भोग्यान्यनेकशः। केन मे निष्कृतिर्जाता यतो गोलोकमाप्नुयाम्। यावन्त्या वर्षधाराश्च तृणानि भूरजः कणाः। यावन्त्यस्तारका व्योम्नि तावत् पापानि सन्ति मे। कथमेतन्मया प्राप्तं वपुर्दिव्यं मनोहरम्। एतत् कारणमत्युग्रं मह्यं ब्रूत हरे प्रियौ। इति वाचमुपाकर्ण्य हरेर्दूतावथोचतुः। अहो देव कथं नैव विज्ञातं साधनं महत्। प्रभो न ज्ञायते कस्मात् मासः सर्वोत्तमोत्तमः। विष्णुप्रियो महापुण्यो नाम्ना वै पुरुषोत्तमः। तस्मिन्स्त्वया तपश्चीर्णम् अशक्यं यत्सुरैरपि। अविज्ञातं महाराज कपिदेहेन कानने। मुखरोगादनाहारव्रतं जातमजानतः। त्वया च कपिचाञ्चल्यात् फलान्युत्कृत्य वृन्ततः। क्षिप्तानि पृथिवीपीठे तृप्तास्तैरितरे जनाः। पानीयमपि नोपीतम् अन्तर्दुःखेन भूरिशः। सञ्जातं ते तपस्तीव्रम् अज्ञानात् पुरुषोत्तमे। परोपकारः सञ्जातः फलपातेन ते नघ। शीतवाता तपारौद्राः सोढा विचरता वने। महातीर्थे वरे रम्ये पञ्चाहं प्लवनं कृतम्। तस्मात् ते स्नानजं पुण्यं मासे श्रीपुरुषोत्तमे। एवं रुग्णस्य ते जातम् अज्ञानात् तपोत्तमम्। तदेतत् सफलं जातम् अनुभूतं त्वयाधुना। व्याजतोऽपि कृते नैव सफलं स्याद् यथा तव। किं पुनः श्रद्धयै तस्मिन् मासे श्रीपुरुषोत्तमे। विधिना कुर्वतः कर्म ज्ञात्वा माहात्म्यमुत्तमम्। यस्त्वया साधितः स्वार्थस्तादृक् कर्तुं च कः क्षमः। यस्मिन्नेकोपवासेन मुच्यते पापराशिभिः। नैतत्तुल्यं भवेत् किञ्चित् पुरुषोत्तमप्रीतिदम्। ते धन्याः कृतकृत्यास्ते तद्व्रतं ये प्रकुर्वति। दुर्लभं मानुषं जन्म भूखण्डे भारताजिरे। तादृशं जनुरासाद्य सेवन्ते पुरुषोत्तमम्। ते सदा सुभगाः पुण्यास् तेषां च सफलो भवः। येषां सर्वोत्तमो मासः स्नानदानजपैर्गतः। दानानि पितृकार्याणि तपांसि विविधानि च। तानि कोटिगुणान्येव सम्प्राप्ते पुरुषोत्तमे। धिक्तं च नास्तिकं पापं शठं धर्मध्वजं खलम्। पुरुषोत्तममासाद्य स्नानदान विवर्जितः। पुण्यशीलसुशीलाभ्याम् अदृष्टं वर्णितं निजं। तच्छ्रुत्वा चकितो हृष्टः पुलकाङ्कितविग्रहः। तीर्थदेवान् नमस्कृत्य कालाञ्जरगिरिं ततः ननाम काननाधीशान् सर्वगुल्मलतातरून्। ततः प्रदक्षिणीकृत्य विमानं विनयान्वितः। आरुरोह घनश्यामो लसत्पीताम्बरावृतः। पश्यत्सु सर्वदेवेषु गन्धर्वाद्यैरभिष्टुतः। वाद्यमानेषु वाद्येषु किन्नराद्यैर्मुहुर्मुहुः। पुष्पवृष्टिमुचो देवा मन्दं मन्दं मुदान्विताः। सादरं पूजयाञ्चक्रुः पुरन्दरपुरःसराः। ततो जगाम गोलोकं
सानन्दं योगि दुर्लभं गोपगोपी गवां सेव्यं रासमण्डलमण्डितम् यत्र गत्वा न शोचन्ति जरा मृत्युविवर्जिते तत्रासौ क्षित्रशर्मा च पुरुषोत्तमसेवनात् व्याजेनापि मुमोदोच्चैर्विहाय वानरं वपुः द्विभुजं मुरलीहस्तं दृष्ट्वा श्रीपुरुषोत्तमम् श्रीनारायण उवाच इदमाश्चर्यमालोक्य देवाः सर्वे सुविस्मिताः स्वं स्वं स्थानं ययुः सर्वे शंसन्तः पुरुषोत्तमम्। नारद उवाच दिवसस्यादिमे भागे त्वयाह्निकमुदीरितं तद्दिवापरभागीयं कथं कार्यं तपोधनं गृहस्थस्योपकाराय वद मे वदतां वरं सदा सर्वोपकाराय चरन्ति हि भवादृशाः। श्रीनारायण उवाच प्रातः कालोदितं कर्म समाप्य विधिवत्ततः कृत्वा माध्याह्निकीं संध्यां तिलतर्पणमाचरेत् देवा मनुष्याः पशवो वयांसि सिद्धाश्च यक्षोरगदैत्यसङ्घाः प्रेता पिशाचा उर्गाः समस्ता ये चान्नमिच्छन्ति मयात्र दत्तम् ततः पञ्चमहायज्ञान् कुर्याद्भूतबलिं ततः काकस्य च शुनश्चैव बलिं दत्त्वैवमुच्चरन् इत्युक्त्वा सर्वभूतेभ्यो बलिं दद्यात् पुनः पृथक् तत आचम्य विधिवत् श्रद्धया प्रीतमानसः द्वारावलोकनं कुर्यात् अतिथिग्रहणाय च गोदोहकालं भाग्यात्तु प्राप्तश्चेदतिथिर्यदि आदौ सत्कृत्य वचसा देववत् पूजयेत् सुधीः तोषयेत् परया भक्त्या यथा शक्त्यन्नपानतः भिक्षां च भिक्षवे दद्याद् विधिवद् ब्रह्मचारिणे आकल्पितान्नादुद्धृत्य सर्वव्यञ्जनसंयुतात् यतिश्च ब्रह्मचारी च पक्वान्न स्वामिनावुभौ तयोरन्नवदत्वैव भुक्त्वा चान्द्रायणं चरेत् यतिहस्ते जलं पूर्वं दद्याद्भैक्षं पुनर्जलं तदभैक्षं मेरुणा तुल्यं तज्जलं सागरोपमम् सत्कृत्य भिक्षवे भिक्षां यः प्रयच्छति मानवः गोप्रदानसमं पुण्यम् इत्याह भगवान् यमः ततश्च भोजनं कुर्यात् प्राङ्मुखो मौनमास्थितः प्रशस्ते शुद्धपात्रे च भुञ्जीतान्नमकुत्सयन् नैकवासाः समश्नीयात् श्वासने निजभाजने स्वयमासनमारुह्य स्वस्थचित्तः प्रसन्नधीः एक एव तु यो भुङ्क्ते स्वकीये कांस्य भाजने चत्वारि तस्य वर्धन्त आयुः प्रज्ञा यशो बलम् सत्यं त्वर्तेति मन्त्रेण जलमादाय पाणिना परिषिच्य च भोक्तव्यं सघृतं व्यञ्जनान्वितम् भोजनात् किञ्चिदन्नाग्र्यम् आदायैवं समुच्चरेत् नमो भूपतये पूर्वं भुवनपतये नमः भूतानां पतये पश्चात् धर्माय च ततो बलिं दत्त्वा च चित्रगुप्ताय भूतेभ्य इदमुच्चरेत् यत्र क्वचन संस्थानां क्षुत्रिशोपहतात्मनां भूतानां तृप्तये क्षय्यम् इदमस्तु यथा सुखम् प्राणायापानसंज्ञाय व्यानाय च ततः परम् उदानाय ततो ब्रूयात् समानाय ततः परम् प्रणवं पूर्वमुच्चार्य स्वाहान्ते च घृतप्लुतं पञ्चकृत्वोग्रसेदन्नं जिह्वया न तु दंशयेत् ततश्च तन्मना भूत्वा भुञ्जीत मधुरं पुरः लवणाम्लौ तथा मध्ये कटुतिक्तौ ततः परम् प्राग्द्रवं पुरुषो स्नीयात् मध्ये तु कठिनासनम् अन्ते पुनर्द्रवाशीतु बलारोग्येन मुञ्चति
अष्टौ ग्रासा मुनेर्भक्ष्याः षोडशारण्यवासिनः 32 गृहस्थस्य त्वमितं ब्रह्मचारिणः नाद्याच्छास्त्रविरुद्धं तु भक्ष्यभोज्यादिकं द्विजः अभोज्यं प्राहुराहारं शुष्कं पर्युषितं तथा सर्वं सशेषमश्नीयात् घृतपायसवर्जितम् अग्राङ्गुलिषु तच्छेषं निधाय भोजनोत्तरम् जलपूर्णाञ्जलिं कृत्वा पीत्वा चैव तदर्धकम् अग्राङ्गुलिस्थितं शेषं भूमौ दत्त्वाञ्जलिर्जलम् शेषं निसिञ्चेत् तत्रैव पठन मन्त्रमिमं बुधा अन्यथा पापभाग विप्रः स्यात् अन्यथा पापभाग विप्रः प्रायश्चित्तेन शुध्यति रौरवे पूजनिलये पद्मार्बुदनिवासिनाम् अर्थिनामुदकं दत्तम् अक्षय्यमुपतिष्ठतु निशिच्यानेन मन्त्रेण कुर्याद्दन्तविशोधनम् आचम्य पात्रमुत्सार्य किञ्चिदार्द्रेण पाणिना ततः परं समुत्थाय बहिः स्थित्वा समाहितः शोधयेन्मुखहस्तं च मृदा शुद्धजलेन च कृत्वा 16 गण्डूषान् शुद्धो भूत्वा सुखासनः इमौ मन्त्रौ पठन्नेव पाणिनोदरमालभेत् अगस्त्यं कुम्भकर्णं च शनिं च वडवानलम् आहार परिपाकार्थं स्मरेद् भीमं च पंचमम् आतापि मारितो येन वातापि च निपातितः समुद्रः शोषितो येन समेगस्त्यः प्रसीदतु ततः श्रीकृष्णदेवस्य कुर्वीत स्मरणं मुदा भूयोऽप्याचम्य कर्तव्यं ततस्ताम्बूलभक्षणम् भुक्तोपविष्टः श्रीकृष्णं परं ब्रह्म विचारयेत् सच्छास्त्रादिविनोदेन सन्मार्गाद्यविरोधिना ततश्चाध्यात्मविद्यायाः कुर्वीत श्रवणं सुधीः सर्वथा वृत्तिहीनोऽपि मुहूर्तं स्वस्थमानसः श्रुत्वा धर्मं विजानाति श्रुत्वा पापं परित्यजेत् श्रुत्वा निवर्तते मोहः श्रुत्वा ज्ञानामृतं लभेत् नीचोऽपि श्रवणेनाशु श्रेष्ठत्वं प्रतिपद्यते श्रेष्ठोऽपि नीचतां याति रहितः श्रवणेन च व्यवहारं ततः कुर्याद् बहिर्गत्वा यथा सुखं श्रीकृष्णं मनसा ध्यायेत् सर्वसिद्धिप्रदायकम् सूर्येस्तशिखरं प्राप्ते तीर्थं गत्वाथवा गृहं सायं सन्ध्यामुपासीत धौताङ्घ्रिः सपवित्रकः यः प्रमादान्न कुर्वीत सायं सन्ध्यां द्विजाधमः स गोवधमवाप्नोति मृतेरौरवमाप्नुयात् कदाचित् काललोपेऽपि सङ्कटे वा पथि स्थितः आनिशीथात् प्रकुर्वीत सायं सन्ध्यां द्विजोत्तमः यस्त्रिसन्ध्यमुपासीत ब्राह्मणः श्रद्धयान्वितः तत्तेजो वर्धतेत्यन्तं घृतेनेव हुताशनः सादित्यां पश्चिमां सन्ध्याम् अर्धास्तमितभास्करं प्राणानायम्य सम्प्रोक्ष्य मन्त्रेणाब्दैवतेन तु सायमग्निश्चमेत्युक्त्वा प्रातः सूर्येत्यपः पिबेत् प्रत्यङ्मुखोपविष्टस्तु वाग्यतः सुसमाहितः प्रणवव्याहृतियुतां गायत्रीं तु जपेत्ततः अक्षसूत्रं समादाय सम्यगातारकोदयात् वारुणीभिस्तदादित्यम् उपस्थाय प्रदक्षिणं कुर्वन् दिशो नमस्कुर्यात् दिगीशांश्च पृथक् पृथक् उपास्य पश्चिमां सन्ध्यां हुत्वाग्निम् अश्नीयात् ततः भृत्यैः परिवृतो भूत्वा नातितृप्तोऽथ संविशेत्
सायं प्रातर्वैश्वदेवः कर्तव्यो बलिकर्म च अनश्नतापि सततम् अन्यथा किल्बिषी भवेत्। कृतपादादिशौचस्तु भुक्त्वा सायं ततो गृही गच्छेच्छय्यां ततो मृद्वीम् उपधान समन्विताम्। स्वगृहे प्राक्शिराः शेति श्वासुरे दक्षिणाशिरः प्रवासे पश्चिमशिरः न कदाचिदुदक्षिरः। रात्रिसूक्तं जपेत् स्मृत्वा देवांश्च सुखशायिनः नमस्कृत्याव्ययं विष्णुं समाधिस्थः स्वपेन्निशि। अगस्त्यो माधवश्चैव मुचुकुन्दो महाबलः कपिलो मुनिरास्तिकः पञ्चैते सुखशायिनः। माङ्गल्यं पूर्णकुम्भं च शिरःस्थाने निधाय च वैदिकैर्गारुडैर्मन्त्रैः रक्षां कृत्वा जस्वपेत् ततः। ऋतुकालाभिगामी स्यात् स्वदारनिरतः सदा पर्ववर्जं व्रजेदीनां तद्व्रतिरतिकाम्यया। प्रदोष पश्चिमौ यामौ वेदाभ्यासेन यौनयेत् यामद्वयं शयानस्तु ब्रह्मभूयाय कल्पति। एवं सर्वमशेषेण कृत्य जातं दिने दिने कर्तव्यं गृहीभिः सम्यक् गृहस्थाश्रमलक्षणम्। अहिंसा सत्यवचनं सर्वभूतानुकम्पनं शमोदानं यथाशक्ति गार्हस्थ्यो धर्म उच्यते। परदारेष्वसंसर्गो धर्मस्त्री परिरक्षणम् अदत्तादानविरमो मधुमांसविवर्जनम्। एष पञ्चविधो धर्मो बहुशाखः सुखोदयः देहिभिर्देहपरमैः कर्तव्यो देहसम्भवः। श्रीनारायण उवाच अशेषवेदोक्तमिदं चरित्रम् एतद्गृहस्थाश्रमलक्षणं हि उक्तं समासेन च लक्षणेन तुभ्यं मुने लोकहिताय सम्यक्। इति श्री बृहन्नारदीय पुराणे पुरुषोत्तममासमाहात्म्ये श्रीनारायण नारद संवादे आहनिक कथनं नाम 39 श्री पुरुषोत्तमार्पणमस्तु।